चरकसंहिता चिकित्सास्थानम् अष्टमोऽध्यायः राजयक्ष्मचिकित्सितम्। अथातो राजयक्ष्मचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। दिवौकसां कथयतां ऋषिभिर्वै श्रुता कथा, कामव्यसनसंयुक्ता पौराणी शशिनं प्रति। रोहिण्यामतिसक्तस्य शरीरन्नानुरक्षतः, आजगामाल्पतामिन्दोर्देहः स्नेहपरीक्षयात्। दुहितॄणामसंभोगाच्छेषाणाय च प्रजापतेः, क्रोधो निःश्वासरूपेण मूर्तिमान् निःसृतो मुखात्। प्रजापतेर्हि दुहितॄरष्टाविंशतिमंशुमान्, भार्यार्थं प्रतिजग्राह न च सर्वा स्ववर्तत। गुरुणा तमवध्यातं भार्यास्वसमवर्तिनं, रजः परीतमबलं यक्ष्मा शशिनमाविशत्। सोऽभिभूतोऽतिमहता गुरुक्रोधेन निष्प्रभः, देवदेवर्षिसहितो जगाम शरणं गुरुम्। अथ चन्द्रमसः शुद्धां मतिं बुद्ध्वा प्रजापतिः, प्रसादं कृतवान् सोमस्ततोऽश्विभ्यां चिकित्सितः। स विमुक्तग्रहश्चन्द्रो विरराजविशेषतः, ओजसा वर्धितोऽश्विभ्यां शुद्धं सत्त्वमवाप च। क्रोधो यक्ष्मा ज्वरो रोग एकार्थो दुःखसंज्ञकः, यस्मात् स राज्ञः प्रागासीद् राजयक्ष्मा ततो मतः। स यक्ष्मा हुङ्कृतोऽश्विभ्यां मानुषं लोकमागतः, लब्ध्वा चतुर्विधं हेतुं समाविशति मानवान्। अयथाबलमारम्भं वेगसन्धारणं क्षयं, यक्ष्मणः कारणं विद्याच्चतुर्थं विषमाशनम्। युद्धाध्ययनभाराध्वलङ्घनप्लवनादिभिः, पतनैरभिघातैर्वा साहसैर्वा तथा परैः। अयथाबलमारम्भैर्जन्तोरुरसि वीक्षते, वायुः प्रकुपितो दोषावुदीर्योभौ प्रधावति। स शिरस्थः शिरःशूलं करोति गलमाश्रितः, कण्ठोध्वंसं च कासं च स्वरभेदमरोचकम्। पार्श्वशूलं च पार्श्वस्थो वर्चोभेदं गुदे स्थितः, जृम्भां ज्वरं च सन्धिस्थ उरःस्थश्चोरसो रुजम्। क्षणनादुरसः कासात् कफं ष्ठीवेत्स शोणितं, जर्जरेणोरसा कृच्छ्रमुरः शूलातिपीडितः। इति साहसिको यक्ष्मा रूपैरेतैः प्रपद्यते, एकादशभिरात्मज्ञो भजेत्तस्मान्न साहसम्। ह्रीमत्वाद्वा घृणित्वाद्वा भयाद्वा वेगमागतं, वातमूत्रपुरीषाणान् निगृह्णाति यदा नरः। तदा वेगप्रतिघातात् कफपित्ते समीरयन्, ऊर्ध्वन्तीर्यगधश्चैव विकारान् कुरुते निलः। प्रतिश्यायै च कासं च स्वरभेदमरोचकम्, पार्श्वशूलं शिरःशूलं ज्वरमंसावमर्दनम्। अङ्गमर्दं मुहुश्छर्दिं वर्चोभेदं त्रिलक्षणं, रूपाण्येकादशैतानि यक्ष्मायैरुच्यते महान्। ईर्ष्योत्कण्ठाभयत्रासक्रोधशोकातिकर्षणात्, अतिव्यवायानशनाच्छुक्रमोजश्च हीयते। ततः स्नेहक्षयाद्वायुर्वृद्धो दोषावुदीरयन्, प्रतिश्यायै ज्वरं कासमङ्गमर्दं शिरोरुजम्। श्वासं विड्भेदमरुचिं पार्श्वशूलं स्वरक्षयं, करोति चांससन्तापमेकादशगदानिमान्। लिङ्गान्यावेदयन्त्येतान्येकादशमहागदं, सम्प्राप्तं राजयक्ष्माणं क्षयात् प्राणक्षयप्रदम्। विविधान्यन्नपानानि वैषम्येण समश्नतः, जनयन्त्यामयान् घोरान् विषमान् मारुतादयः।
स्रोतांसि रुधिरादीनां वैषम्याद्विषमं गताः रुद्ध्वा रोगाय कल्पन्ते पुष्यन्ति च न धातवः। प्रतिश्यायं प्रसेकञ्च कासञ्छर्दिमरोचकं ज्वरमंसाभितापञ्च छर्दनं रुधिरस्य च पार्श्वशूलं शिरःशूलं स्वरभेदमथापि च कफपित्तानिलकृतं लिङ्गं विद्याद्यथाक्रमम् इति व्याधिसमूहस्य रोगराजस्य हेतुजं रूपमेकादशविधं हेतुश्चोक्तश्चतुर्विधः। पूर्वरूपं प्रतिश्यायो दौर्बल्यं दोषदर्शनम् अदोषेष्वपि भावेषु काये बीभत्सदर्शनम् घृणित्वमश्नतश्चापि बलमांसपरीक्षयः स्त्रीमध्यमांसप्रियता प्रियता चावगुण्ठने मक्षिकाघुणकेशानां तृणानां पतनानि च प्रायोन्नपाने केशानां नखानां चाभिवर्धनम् पतत्रिभिः पतङ्गैश्च श्वापदैश्चाभिधर्षणम् स्वप्ने केशास्थिराशीनां भस्मनश्चाधिरोहणम् जलाशयानां शैलानां वनानां ज्योतिषामपि शुष्यतां क्षीयमाणानां पततां यच्च दर्शनम् प्राग्रूपं बहुरूपस्य तज्ज्ञेयं राजयक्ष्मणः रूपं त्वस्य यथोद्देशं निर्देक्ष्यामि सभेषजम् यथा स्वेनोष्मणा पाकं शारीरा यान्ति धातवः स्रोतसा च यथा स्वेन धातुः पुष्यति धातुतः स्रोतसां सन्निरोधाच्च रक्तादीनां च संक्षयात् धातूष्मणाय चापचयाद् राजयक्ष्मा प्रवर्तते। तस्मिन् काले पचत्यग्निर्यदन्नं कोष्ठसंश्रितं मलीभवति तत् प्रायः कल्पते किञ्चिदोजसे तस्मात् पुरीशं संरक्ष्य विशेषाद् राजयक्ष्मिणः सर्वधातुक्षयार्थस्य बलं तस्य हि विड्बलम् रसः स्रोतस्सु रुद्धेषु स्वस्थानस्थो विदह्यते स ऊर्ध्वं कासवेगेन बहुरूपः प्रवर्तते जायन्ते व्याधयश्चातः षडेकादश वा पुनः येषां सङ्घातयोगेन राजयक्ष्मेति कथ्यते कासोंसतापो वैश्वर्यं ज्वरः पार्श्वशिरोरुजा छर्दनं रक्तकफयोः श्वासवर्चो गदो रुचिः रूपाण्येकादशैतानि यक्ष्मणः षडिमानि वा कासो ज्वरः पार्श्वशूलं स्वरवर्चो गदो रुचिः सर्वैरर्धैस्त्रिभिर्वापि लिङ्गैर्मांसबलक्षये युक्तो वर्ज्यश्चिकित्स्यस्तु सर्वरूपोऽप्यतोऽन्यथा घ्राणमूले स्थितः श्लेष्मा रुधिरं पित्तमेव वा मारुताद्मातशिरसो मारुतं श्यायते प्रतिश्यायस्ततो घोरो जायते देहकर्षणः तस्य रूपं शिरःशूलं गौरवं घ्राणविप्लवः ज्वरः कासः कफोत्क्लेशः स्वरभेदो रुचिः क्लमः इन्द्रियाणामसामर्थ्यं यक्ष्मा चातः प्रजायते पिच्छिलं बहलं विस्रं हरितं श्वेतपीतकं कासमानो रसंयक्ष्मि निष्ठीवति कफानुगम् अंसपार्श्वाभितापश्च सन्तापः करपादयोः ज्वरः सर्वाङ्गगश्चेति लक्षणं राजयक्ष्मणः वातात् पित्तात् कफाद् रक्तात् कासवेगात् सपीनसात् स्वरभेदो भवेद्वाताद् रूक्षः क्षामश्चलः स्वरः तालुकण्ठपरिप्लोषः पित्ताद् वक्तुमसूयते कफाद्भेदो विबद्धश्च स्वरः खुरखुरायते सन्नो रक्तविबद्धत्वात् स्वरः कृच्छ्रात् प्रवर्तते
कासातिवेगात् कषणः पीनसात् कफवातिकः पार्श्वशूलं त्वनियतं सङ्कोचायामलक्षणं शिरः शूलं ससन्तापं यक्ष्मिणः स्यात् स गौरवम् अभिसन्ने शरीरे तु यक्ष्मिणो विषमाशनात् कण्ठात् प्रवर्तते रक्तं श्लेष्माचोत्क्लिष्टसञ्चितः रक्तं विबद्धमार्गत्वान् मांसादीन्नानुपद्यते आमाशयस्थमुत्क्लिष्टं बहुत्वात् कण्ठमेति च वातश्लेष्मविबद्धत्वादुरसः श्वासमृच्छति दोषैरुपहते चाग्नौ सपिच्छमतिसार्यते पृथक् दोषैः समस्तैर्वा जिह्वाहृदयसंश्रितैः जायते रुचिराहारे दुष्टैरर्थैश्च मानसैः कषायतिक्तमधुरैर्विद्यान्मुखरसैः क्रमात् वाताद्यैररुचिं जातां मानसीं दोषदर्शनात् अरोचकात् कासवेगात् दोषोत्क्लेशाद् भयादपि छर्दिर्या सा विकाराणामन्येषामप्युपद्रवः सर्वस्त्रिदोषजो यक्ष्मा दोषाणान्तु बलाबलं परीक्ष्यावस्थिकं वैद्यः शोषिणं समुपाचरेत् प्रतिश्याये शिरः शूले कासे श्वासे स्वरक्षये पार्श्वशूले च विविधाः क्रियाः साधारणी शृणु पीनसे स्वेदमभ्यङ्गन् धूममालेपनानि च परिषेकावगाहांश्च यावकं वाट्यमेव च लवणाम्लकटूष्णांश्च रसान् स्नेहोपबृंहितान् लावतित्तिरिदक्षाणां वर्तकानां च कल्पयेत् सपिप्पलीकं सयवं सकुलत्थं सनागरं दाडिमामलकोपेतं स्निग्धमाजं रसं पिबेत् तेन षड्विनिवर्तन्ते विकाराः पीनसादयः मूलकानां कुलत्थानां यूषैर्वा सूपकल्पितैः यवगोधूमशाल्यन्नैर्यथासात्म्यमुपाचरेत् पिबेत् प्रसादं वारुण्या जलं वा पाञ्चमूलिकं धान्यनागरसिद्धं वा तामलक्याथवा श्रुतं पर्णिनीभिश्चतस्रुभिस्तेन चान्नानि कल्पयेत् कृशरोत्कारिकामाश कुलत्थ यवपायसैः शङ्करस्वेदविधिना कण्ठं पार्श्वमुरः शिरः स्वेदयेत् पत्रभङ्गेण शिरश्च परिषेचयेत् बलागुडूची मधुकश्रुतैर्वा वारिभिः सुखैः बस्तमत्स्य शिरोभिर्वा नाडीस्वेदं प्रयोजयेत् कण्ठे शिरसि पार्श्वे च पयोभिर्वा सवातिकैः औदकानूपमांसानि सलिलं पाञ्चमूलिकं सस्नेहमारनालं वा नाडीस्वेदे प्रयोजयेत् जीवन्त्याः शतपुष्पाया बलाया मधुकस्य च वचाया वेशवारस्य विदार्या मूलकस्य च औदकानूपमांसानामुपनाहाः सुसंस्कृताः शस्यन्ते सचतुस्नेहाः शिरः पार्श्वांसशूलिनां शतपुष्पासमधुकं कुष्ठं तगरचन्दने आलेपनं स्यात् सघृतं शिरः पार्श्वांसशूलनुत् बलारास्नातिलाः सर्पिर्मधुकं नीलमुत्पलं पलङ्कषादेवदारु चन्दनं केशरं घृतं वीराबला विदारी च कृष्णगन्धा पुनर्नवा शतावरी पयस्या च कतृणं मधुकं घृतं चत्वार एते श्लोकार्धैः प्रदेहाः परिकीर्तिताः शस्ताः संसृष्टदोषाणां शिरः पार्श्वांसशूलिनां नावनं धूमपानानि स्नेहाश्चौत्तरभक्तिकाः तैलान्यभ्यङ्गयोगीनि बस्तिकर्म तथा परम् शृङ्गालाभुजलौकोभिः प्रदुष्टं व्यधनेन वा
शिरः पार्श्वांसशूलेषु रुधिरं तस्य निर्हरेत्। प्रदेहः सघृतश्चेष्टः पद्मकोशीरचन्दनैः दूर्वा मधुकमैजिष्ठा केशरैर्वा घृता प्लुतैः। प्रपौण्डरीकनिर्गुण्डी पद्मकेशरमुत्पलं कशेरुकाः पयस्या च ससर्पिष्कं प्रलेपनम्। चन्दनाद्येन तैलेन शतधौतेन सर्पिषा अभ्यङ्गः पयसा सेकः शस्तश्च मधुकाम्बुना। माहेन्द्रेण सुशीतेन चन्दनादिश्रुतेन वा परिषेकः प्रयोक्तव्य इति संशमनी क्रिया। दोषाधिकानां वमनं शस्यते सविरेचनं स्नेहस्वेदोपपन्नानां सस्नेहं यन्नकर्षणम्। शोषीमुञ्चति गात्राणि पुरीषस्रंसनादपि अबलापेक्षिणीं मात्रां किं पुनर्यो विरिच्यते। योगान् संशुद्धकोष्ठानां कासे श्वासे स्वरक्षये शिरः पार्श्वांसशूलेषु सिद्धानेतान् प्रयोजयेत्। बलाविदारिगन्धाद्यैर्विदार्या मधुकेन वा सिद्धं सलवणं सर्पिर्नस्यं स्यात् स्वर्यमुत्तमम्। प्रपौण्डरीकं मधुकं पिप्पली बृहती बला क्षीरं सर्पिश्च तत्सिद्धं स्वर्यं स्यान्नावनं परम्। शिरः पार्श्वांसशूलघ्नं कासश्वासनिबर्हणं प्रयुज्यमानं बहुशो घृतैचौत्तरभक्तिकम्। दशमूलेन पयसा सिद्धं मांसरसेन च बलागर्भं घृतं सद्यो रोगानेतान् प्रबाधते। भक्तस्योपरि मध्ये वा यथाग्न्यभ्यवचारितं रास्नाघृतं वा सक्षीरं वा बलाघृतम्। लेहान् कासापहान् स्वर्यान् श्वासहिक्का निबर्हणान् शिरः पार्श्वांसशूलघ्नान् स्नेहांश्चातः परं शृणु। घृतं खर्जूरमृद्विका शर्करा क्षौद्रसंयुतं सपिप्पलीकं वैश्वर्यकासश्वासज्वरापहम्। दशमूलश्रुतात् क्षीरात् सर्पिर्यदुदीयान्नवं सपिप्पलीकं सक्षौद्रं तत्परं स्वरबोधनम्। शिरः पार्श्वांसशूलघ्नं कासश्वासज्वरापहं पञ्चभिः पञ्चमूलैर्वा श्रुताद्यदुदीयाद्घृतं। पञ्चानां पञ्चमूलानां रसे क्षीरचतुर्गुणे सिद्धं सर्पिर्जयत्येतद्यक्ष्मणः सप्तकं बलम्। खर्जूरं पिप्पली द्राक्षा पथ्या शृङ्गी दुरालभा त्रिफला पिप्पली मुस्तं शृङ्गाटगुडशर्कराः। वीराशटी पुष्कराख्यं सुरसः शर्करागुडः नागरैचित्रको लाजाः पिप्पल्यामलकं गुडः। श्लोकार्धैर्विहितानेतान् लीह्यान्ना मधुसर्पिषा कासश्वासापहान् स्वर्यान् पार्श्वशूलापहांस्तथा। सितोपलान् तुगाक्षीरीं पिप्पलीं बहुलान् त्वचं अन्त्यादूर्ध्वं द्विगुणितल्लेहयेन्मधुसर्पिषा। चूर्णितं प्राशयेद्वा तच्छ्वासकासकफातुरं सुप्तजिह्वारोचकिनमल्पाग्निं पार्श्वशूलिनम्। हस्तपादाङ्गदाहेषु ज्वरे रक्ते तथोर्ध्वगे वासाघृतं शतावर्या सिद्धं वा परमं हितम्। दुरालभां श्वदंष्ट्राणि च चतस्रः पर्णिनीर्बलां भागान् फलोन्मितान् कृत्वा फलं पर्पटकस्य च। पचेद्दशगुणे तोये दशभागावशेषिते रसे सुपूते द्रव्याणामेषां कल्कान् समावपेत्। षट्याः पुष्करमूलस्य पिप्पलीत्रायमाणयोः तामलक्याः किरातानां तिक्तस्य कुटजस्य च। फलानां सारिवायाश्च सुपिष्टान् कर्षसंमितान् ततस्तेन घृतप्रस्थं क्षीरद्विगुणितं पचेत्।
ज्वरन्दाहं भ्रमङ्कासमंसपार्श्वशिरोरुजं तृष्णाञ्छर्दिमतीसारमेतत्सर्पिर्व्यपोहति। जीवन्तीं मधुकन्द्राक्षां फलानि कुटजस्य च शटीं पुष्करमूलै च व्याघ्रीं गोक्षुरकं बलाम्। नीलोत्पलन्तामलकीं त्रायमाणान् दुरालभां पिप्पली च समं पिष्ट्वा घृतं वैद्यो विपाचयेत्। एतद्व्याधिसमूहस्य रोगेशस्य समुत्थितं रूपमेकादशविधं सर्पिरग्र्यं व्यपोहति। बलां स्थिरां कृष्णिपर्णीं बृहतीं सनिदिग्धिकां साधयित्वा रसे तस्मिन् पयो गव्यं सनागरम्। द्राक्षाखर्जूरसर्पिर्भिः पिप्पल्या च श्रुतं सह सक्षौद्रै ज्वरकासघ्नं स्वर्यै चैतत् प्रयोजयेत्। आजस्य पयसश्चैवं प्रयोगो जाङ्गलारसाः यूषार्थे चणका मुद्गा मकुष्ठाश्चोपकल्पिताः। ज्वराणां शमनीयो यः पूर्वमुक्तः क्रियाविधिः यक्ष्मिणाय ज्वरदाहेषु ससर्पिष्कः प्रशस्यते। कफप्रसेके बलवान् श्लैष्मिकश्छर्दयेन्नरः पयसा फलयुक्तेन माधुकेन रसेन वा सर्पिष्मत्या यवाग्वा वा वमनीयोपसिद्धया वान्तोन्नकाले लघ्वन्नमाददीत सदीपनम्। यवगोधूममाध्वीकसिध्वरिष्टसुरासवान् जाङ्गलानि च शूल्यानि सेवमानः कफञ्जयेत्। श्लेष्मणोऽतिप्रसेकेन वायुः श्लेष्माणमस्यति कफप्रसेकं तं विद्वान् स्निग्धोष्णेनैव निर्जयेत्। क्रिया कफप्रसेके या वम्यां सैव प्रशस्यते हृद्यानि चान्नपानानि वातघ्नानि लघूनि च। प्रायेणोपहताग्नित्वात् सपिच्छमतिसार्यते प्राप्नोति चास्य वैरस्यं न चान्नमभिनन्दति। तस्याग्निदीपनान् योगानतिसारनिबर्हणान् वक्त्रशुद्धिकरान् कुर्यादरुचिप्रतिबाधकान्। सनागरान् इन्द्रयवान् पाययेत्तण्डुलाम्बुना सिद्धां यवागुञ् जीर्णे च चाङ्गेरी तक्रदाडिमैः। पाठाबिल्वञ् यमानी च पातव्यं तक्रसंयुतं दुरालभा शृङ्गवेरं पाठा च सुरया सह। जम्ब्वाम्रमध्यं बिल्वञ् च सकपित्थं सनागरं पेयामण्डेन पातव्यमतिसारनिवृत्तये। एतानेव च योगान् स्त्रीन् पाठादीन् कारयेत् खडान् ससूप्य धान्यान् सस्नेहान् साम्लान् सङ्ग्रहणान् परम्। वेतसार्जुनजम्बूनां मृणालीकृष्णगन्धयोः श्रीपर्ण्या मदयन्त्याश्च यूथिकायाश्च पल्लवान्। मातुलुङ्गस्य धातक्या दाडिमस्य च कारयेत् स्नेहाम्ललवणोपेतान् खडान् साङ्ग्राहिकान् परम्। चाङ्गेर्याश्चुक्रिकायाश्च दुग्धिकायाश्च कारयेत् खडान् दधिसरोपेतान् ससर्पिष्कान् सदाडिमान्। मांसानाल्लघुपाकानां रसाः साङ्ग्राहिकैर्युताः व्यञ्जनार्थं प्रशस्यन्ते भोज्यार्थं रक्तशालयः। स्थिरादिपञ्चमूलेन पाने शस्तं श्रुतं जलं तक्रं सुरा सचुक्रीका दाडिमस्याथवा रसः। इत्युक्तं भिन्नशकृतान् दीपनं ग्राहि भेषजम्। परं मुखस्य वैरस्य नाशनं रोचनं शृणु। द्वौ कालौ दन्तपवनं भक्षयेन्मुखधावनं तद्वत् प्रक्षालयेदास्यन् धारयेत् कवलग्रहान्। पिबेद्धूमं ततो मृष्टमद्याद्दीपनपाचनं भेषजं पानमन्नै च हितमिष्टोपकल्पितम्। त्वङ्मुस्तमेला धान्यानि मुस्तमामलकं त्वचं दार्वी त्वचो यवानी च
तेजोह्वा पिप्पली तथा। यवानी तिन्तिडीकै च पैचैते मुखधावनाः श्लोकपादेष्वभिहिता रोचना मुखशोधनाः। गुटिकान् धारयेदास्ये चूर्णैर्वा शोधयेन्मुखम् एषामालोडितानां वा धारयेत् कवलग्रहान्। सुरामाध्वीकसीधूनां तैलस्य मधुसर्पिषोः कवलान् धारयेदिष्टान् क्षीरस्येक्षुरसस्य च। यवानीं तिन्तिडीकै च नागरं साम्लवेतसं दाडिमं बदरै चाम्लं कार्षिकै चोपकल्पयेत्। धान्यसौवर्चलाजाजीवराङ्गै चार्धकार्षिकं पिप्पलीनां शतैचैकं द्वे शते मरिचस्य च। शर्करायाश्च चत्वारि फलान्येकत्र चूर्णयेत् जिह्वाविशोधनं हृद्यं तच्चूर्णं भक्तरोचनम्। हृत्प्लीहपार्श्वशूलघ्नं विबन्धानाहनाशनं कासश्वासहरं ग्राहि ग्रहण्यर्शो विकारनुत् इति यवानी षाडवम्। तालीशपत्रं मरिचं नागरं पिप्पली शुभा यथोत्तरं भागवृद्ध्या त्वगेले चार्धभागिके। पिप्पल्यष्टगुणा चात्र प्रदेयासितशर्करा कासश्वासारुचिहरं तच्चूर्णं दीपनं परम्। हृत्पाण्डुग्रहणी दोष शोषप्लीहज्वरापहं वम्यतीसारशूलघ्नं मूढवातानुलोमनम्। कल्पयेद्गुटिकां चैतच्चूर्णं पक्त्वासितोपलां गुटिकाह्यग्निसंयोगाच्चूर्णाल्लघुतराः स्मृताः इति तालीशाद्यै चूर्णं गुटिकाश्च। शुष्यतां क्षीणमांसानां कल्पितानि विधानवित् दद्यान्मांसादमांसानि बृहणानि विशेषतः। शोषिणे बार्हिणं दद्याद्बर्हिशब्देन चापरान् गृध्रानुलूकांश्चाशांश्च विधिवत् सूपकल्पितान्। काकांस्तित्तिरिशब्देन वर्मिशब्देन चोरगान् भृष्टान् मत्स्यान्त्रशब्देन दद्याद्गण्डूपदानपि। लोपाकान् स्थूलनकुलान् बिडालांश्चोपकल्पितान् शृगालशावांश्च पिषक् शशशब्देन दापयेत्। सिंहान् वृक्षांस्तरक्षूंश्च व्याघ्रानेवं विधांस्तथा मांसादान् मृगशब्देन दद्यान्मांसाभिवृद्धये। गजखड्गितुरङ्गाणां वेशवारीकृतं वृषक् दद्यान्महिषशब्देन मांसं मांसाभिवृद्धये। मांसेनोपचिताङ्गानां मांसं मांसकरं परं तीक्ष्णोष्णलाघवाच्छस्तं विशेषान् मृगपक्षिणाम्। मांसानि यान्यनभ्यासादनिष्टानि प्रयोजयेत् तेषूपधा सुखं भोक्तुं तथा शक्यानि तानि हि। जानैजुगुप्सन्नैवाद्याज्जग्धं वा पुनरुल्लिखेत् तस्माच्छद्मोपसिद्धानि मांसान्येतानि दापयेत्। बर्हितित्तिरिदक्षाणां हंसानां शूकरोष्ट्रयोः खरगोमहिषाणां च मांसं मांसकरं परम्। योनिरष्टविधा चोक्ता मांसानामन्नपानिके तां परीक्ष्य भिषग्विद्वान् दद्यान्मांसानि शोषिणे। प्रसहा भूषयानूपवारिजा वारिचारिणः आहारार्थं प्रदातव्या मात्रया वातशोषिणे। प्रतुदाविष्किराश्चैव धन्वजाश्च मृगद्विजाः कफपित्तपरीतानां प्रयोज्याः शोषरोगिणाम्। विधिवत्सूपसिद्धानि मनोज्ञानि मृदूनि च रसवन्ति सुगन्धीनि मांसान्येतानि भक्षयेत्। मांसमेवाश्नतः शोषो माध्वीकं पिबतोऽपि च नियतानल्पचित्तस्य चिरं काये न तिष्ठति।
वारुणीमण्डनित्यस्य बहिर्मार्जनसेविनः अविधारितवेगस्य यक्ष्मा न लभतेऽन्तरम्। प्रसन्नां वारुणीं सीधुमरिष्टानासवान् मधु यथार्हमनुपानार्थं पिबेन्मांसानि भक्षयन्। मद्यन्तैक्ष्ण्योष्ण्यवैशद्य सूक्ष्मत्वात् स्रोतसां मुखं प्रमथ्य विवृणोत्याशु तन्मोक्षात् सप्तधातवः। पुष्यन्ति धातुपोषाच्च शीघ्रं शोषः प्रशाम्यति। मांसादमांसस्वरसे सिद्धं सर्पिः प्रयोजयेत्। सक्षौद्रं पयसा सिद्धं सर्पिर्दशगुणेन वा सिद्धं मधुरकैर्द्रव्यैर्दशमूलकषायकैः। क्षीरमांसरसोपेतैर्घृतं शोषहरं परं पिप्पलीमूलचव्यचित्रकनागरैः। स यावशूकैः स क्षीरैः स्रोतसां शोधनं घृतं रास्नाबला गोक्षुरकस्थिरा वर्षाभुसाधितं। जीवन्ती पिप्पलीगर्भं स क्षीरं शोषनुद्घृतं यवाग्वा वा पिबेन्मात्राल्लीह्याद्वा मधुना सह। सिद्धानां सर्पिषामेषामद्यादन्नेन वा सह शुष्यतामेष निर्दिष्टो विधिराभ्यवहारिकः। बहिस्पर्शनमाश्रित्य वक्ष्यतेतः परं विधिः स्नेहक्षीराम्बुकोष्ठेषु स्वभ्यक्तमवगाहयेत्। स्रोतो विबन्धमोक्षार्थं बलपुष्ट्यर्थमेव च उत्तीर्णं मिश्रकैः स्नेहैः पुनराक्तैः सुखैः करैः। मृद्नीयात् सुखमासीनं सुखैचोत्सादयेन्नरं जीवन्तीं शतवीर्याय च विकसां स पुनर्नवाम्। अश्वगन्धामपामार्गं तर्कारीं मधुकं बलां विदारीं सर्षपङ्कुष्ठं तण्डुलानतसीफलम्। माशांस्तिलांश्च किण्वै च सर्वमेकत्र चूर्णयेत् यवचूर्णत्रिगुणितं दध्नायुक्तं समाक्षिकम्। एतदुत्सादनं कार्यं पुष्टिवर्णबलप्रदं गौरसर्षपकल्केन कल्कैश्चापि सुगन्धिभिः स्नायादृतुसुखैस्तोयैर्जीवनीयौषधैः श्रुतैः गन्धैः समाल्यैर्वासोभिर्भूषणैश्च विभूषितः। स्पृश्यान् संस्पृश्य सम्पूज्य देवताः सभिषग्द्विजाः इष्टवर्णरसस्पर्शगन्धवत्पानभोजनम्। इष्टमिष्टैरुपहितं सुखमद्यात् सुखप्रदं समातीतानि धान्यानि कल्पनीयानि शुष्यताम्। लघून्यहीनवीर्याणि स्वादूनि गन्धवन्ति च यानि प्रहर्षकारीणि तानि पथ्यतमानि हि। यच्चोपदेक्ष्यते पथ्यं क्षतक्षीणचिकित्सिते यक्ष्मिणस्तत्प्रयोक्तव्यं बलमांसाभिवृद्धये। अभ्यङ्गोत्सादनैश्चैव वासोभिरहतैः प्रियैः यथर्तुविहितैः स्नानैरवगाहैर्विमार्जनैः। बस्तिभिः क्षीरसर्पिर्भिर्मांसैर्मांसरसौदनैः इष्टैर्मद्यैर्मनोज्ञानां गन्धानामुपसेवनैः। सुहृदां रमणीयानां प्रमदानाय च दर्शनैः गीतवादित्रशब्दैश्च प्रियश्रुतिभिरेव च। हर्षणाश्वासनैर्नित्यं गुरूणां समुपासनैः ब्रह्मचर्येण दानेन तपसा देवतार्चनैः। सत्येनाचारयोगेन मङ्गल्यैरप्यहिंसया वैद्यविप्रार्चनाच्चैव रोगराजो निवर्तते। यया प्रयुक्तया चेष्ट्या राजयक्ष्मा पुराजितः तां वेदविहितामिष्टिमारोग्यार्थी प्रयोजयेत्। तत्र श्लोकौ प्रागुत्पत्तिर्निमित्तानि प्राग्रूपं रूपसंग्रहः
समासाद्व्यासतश्चोक्तं भेषजं राजयक्ष्मणः। नामहेतुरसाध्यत्वं साध्यत्वं कृच्छ्रसाध्यता इत्युक्तः संग्रहः कृत्स्नो राजयक्ष्मचिकित्सिते। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने राजयक्ष्मचिकित्सितं नाम 8मोऽध्यायः।